ॐ श्रोत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिमन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अधिकथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते सन् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे तत्र हलन्ताच्च इत्येतस्मिन् सूत्रे हल्ग्रहणं जातिपरम् अस्ति, तस्मात् तितृक्षति तितृंहिषति इत्यादीनि रूपाणि सिद्ध्यन्ति। वस्तुतः तितृक्षति इत्यत्र प्रयोजनं ततः तत्र तितृंहिषति इति इटः पक्षे रूपाणि तत्र उक्तानि। तदनन्तरम् अध्यनगमां सनि इति सूत्रम् अस्माभिः पठितं। सूत्रस्य अर्थः दृष्टः। अजन्तानां हन्तेः अजादेशगमेश्च दीर्घः स्यात् झलादौ सनि इति। तत्र सन्लिटोर्जेः इत्यनेन कुत्वे सति जिगीषति इति रूपं भवति। इति अजन्तस्य सनिपरतः दीर्घस्य इदम् उदाहरणं पठितं। विभाषा चेः इति कुत्वविकल्पे सति चिकीषति चिचीषति इति रूपद्वयं भवति इति तत्र उक्तं। हन् धातोः तु जिघांसति इति उदाहरणम् अस्माभिः साधितं। ततः इणः गमिः इति आदेशविधायकं सूत्रम् अस्माभिः पठितं सनिच इति। इणः गमिः स्यात् सनि न तु बोधने इति सूत्रस्य अर्थः दृष्टः। गमिः इति आदेशानन्तरं जिगमिषति इति रूपं साधितम्। अबोधने इदम् एषा व्यवस्था भवति। बोधने तु प्रतीशिषति, नाम गमि इति आदेशो न भवति इति तत्र अस्माभिः पठितं। ततः तत्रोक्तं यत् इण्वदिकः अधिजिगमिषति। इण्वदिकः इति वार्तिकं पूर्वमपि पठितमासीत्, तत्र पुनः आगत्य स्मृतम्। अतः अधि उपसर्गपूर्वकस्य इक् धातोः, इक् स्मरणे इति धातोः प्रकृते तदेव इण्वद्भावात् गमि इति आदेशो भवति। सनि च इत्यनेन अर्थकथनं तु पूर्ववदेव। ततः तर्हि अध्यनगमां सनि इत्येतस्य प्रयोगः गम् विषये न जायते खलु इति चेत् तत्र उक्तं कर्मणि तङ्। कर्मव्यवस्था यद्यपि अग्रे पठनीया अस्ति। परस्मैपदेषु इत्युक्तेर्नेट्, एवं खलु। क्व तत्र गमैरिट् परस्मैपदेषु इत्यत्र झलादौ सनि इति दीर्घः, एवं खलु। अतः अध्यनगमां सनि इत्यत्र गम् इति यद् गृहीतं तस्य दीर्घस्य उदाहरणं तदेव इण् इत्येतस्य गमिः इति आदेशस्य कर्मणि तङि सति उदाहरणं भवति। समीचीनम्। सद्यः इण् इत्येतस्य गमेः कर्मणि तङि अस्माभिः उदाहरणं पठ्यमानमस्ति, नाम रूपाणि अत्र उच्यमानानि सन्ति। मूले तत्र जिगांस्यते इत्युक्तं। तत्र अस्माभिः लट आरभ्य लङं यावत् रूपाणि उक्तानि सन्ति। विधिलिङः आरभ्य अत्र रूपाणि उक्तव्यानि सन्ति। तत्र
गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। इण्वदिक इति अनेन वार्तिकेन इकधातुरिण्वद्भवति इत्यर्थः। ततश्च सनि च इति गमिरादेश इति भावः कर्मणि तङिति। इण् धातोः इग्धातोश्च सन्नन्तात् कर्मणि लटस्तङित्यर्थः। भावकर्मणोः इत्यनेन इति भावः। परस्मैपदेषु इति गमेरिट् परस्मैपदेषु इत्युक्ते स्तङिनेडित्यर्थः। झलादाविति अध्यनगमां सनि इति झलादौ सनि विहितो दीर्घ इत्यर्थः। जिगांस्यते इति गन्तुम् इष्यते इत्यर्थः। इणो रूपम् इति एतावत्पर्यन्तः च तत्र व्याख्यागतः भागः अस्माभिः पठितः। एतावान् विषयः गते पाठे तत्र प्रवृत्तः। अधुना तावत् अस्माकं क्रमे गतपाठः तु पञ्चमः पाठः आसीत्। अधुना तावत् अस्माकं क्रमे तिङन्ते सन्प्रकरणस्य षष्ठः पाठः तत्र आरब्धो भवति। षष्ठे अस्मिन् पाठे तत्र तदेव नाम जिगांस इति धातोः सन्नन्तस्य धातोः नाम इणः स्थाने गमि इति आदेशं विधाय कर्मणि तङि अत्र अध्यनगमांसनि इत्यस्य प्रवृत्त्या जिगांस इति धातुः यः सम्पन्नः तस्य विधिलिङि रूपाणि कथयामः। तत्र जिगांस्येत जिगांस्येयातां जिगांस्येरन् जिगांस्येथाः जिगांस्येयाथां जिगांस्येध्वं जिगांस्येय जिगांस्येवहि जिगांस्येमहि एवं खलु। ततः लुङि जिगांसि शीष्ट जिगांसि शीयास्तां जिगांसि शीरन् जिगांसि शीष्ठाः जिगांसि शीयास्थां जिगांसि शीध्वं जिगांसि शीय जिगांसि शीवहि जिगांसि शीमहि इति आशीर्लिङ्गि एवं खलु। अधुना लुङि अजिगांसिष्ट अजिगांसिषाताम् अजिगांसिषत अजिगांसिष्ठाः अजिगांसिषाथाम् अजिगांसिष्ठ्वम् अजिगांसिषि अजिगांसिष्वहि अजिगांसिष्महि। समीचीनं। ततः लृङि अजिगांसिष्यत अजिगांसिष्येताम् अजिगांसिष्यन्त अजिगांसिष्यथाः अजिगांसिष्येथाम् अजिगांसिष्यध्वम् अजिगांसिष्ये अजिगांसिष्यावहि अजिगांसिष्यामहि। अग्रे कथयति व्याख्याता अधिजिगांस्यते इति मूले पश्यन्तु। अधिजिगांस्यते इति स्मर्तुम् इष्यते इत्यर्थः। यतोहि इक्स्मरणे खलु रूपं कुतः ज्ञायते इक्स्मरणे इति धातुः अत्र वर्तते इति चेत् तत्र अधि उपसर्गपूर्वकतया एव प्रयुज्यते इक् धातुः इति। इको रूपम् इत्यस्ति। ततः अग्रे अधिजिगांस्यते इत्येतस्यापि रूपाणि वयं वदामः। ततः अग्रे कः विचारः अत्र अस्ति तमपि पश्यामः। तत्र लटि अधिजिगांस्यते अधिजिगांस्येते अधिजिगांस्यन्ते अधिजिगांस्यसे अधिजिगांस्येथे अधिजिगांस्यध्वे अधिजिगांस्ये अधिजिगांस्यावहे अधिजिगांस्यामहे। ततः लिटि अधिजिगांसाञ्चक्रे अधिजिगांसाञ्चक्राते अधिजिगांसाञ्चक्रिरे अधिजिगांसाञ्चक्रिषे अधिजिगांसाञ्चक्राथे अधिजिगांसाञ्चक्रिड्वे अधिजिगांसाञ्चक्रे अधिजिगांसाञ्चक्रिवहे अधिजिगांसाञ्चक्रिमहे। भुविलिटि अधिजिगांसां बभूवे अधिजिगांसां बभूवाते अधिजिगांसां बभूविरे अधिजिगांसां बभूवे नैव अधिजिगांसां बभूविषे अधिजिगांसां बभूवाथे अधिजिगांसां बभूविड्वे अधिजिगांसां बभूवे अधिजिगांसां बभूविवहे अधिजिगांसां बभूविमहे। ततः
असः अनुप्रयोगे अधिजिगांसामासे अधिजिगांसामासाते अधिजिगांसामासिरे अधिजिगांसामासिषे अधिजिगांसामासिड्ढे अधिजिगांसामा क्षन्तव्य अधिजिगांसामासाथे अधिजिगांसामासिड्ढे अधिजिगांसामासे अधिजिगांसामासिवहे अधिजिगांसामासिमहे लुटि अधिजिगांसिता अधिजिगांसितारौ अधिजिगांसितारः अधिजिगांसितासे अधिजिगांसितासाथे अधिजिगांसिताद्वे अधिजिगांसिताहे अधिजिगांसितास्वहे अधिजिगांसितास्महे लृटि अधिजिगांसिष्यते अधिजिगांसिष्येते अधिजिगांसिष्यन्ते अधिजिगांसिष्ये अधिजिगांसिष्ये अधिजिगांसिष्येथे अधिजिगांसिष्यद्वे अधिजिगांसिष्ये अधिजिगांसिष्यावहे अधिजिगांसिष्यामहे ततः लोटि अधिजिगांस्यताम् अधिजिगांस्येताम् अधिजिगांस्यन्ताम् अधिजिगांस्यस्व अधिजिगांस्येथाम् अधिजिगांस्यध्वम् अधिजिगांस्ये अधिजिगांस्या नैव अधिजिगांस्यै अधिजिगांस्यावहै अधिजिगांस्यामहै लङि तत्र अध्यजिगांस्यत् क्षन्तव्यः तत्र लृटि सम्पन्नानि लोटि अपि सम्पन्नानि आम् इदानीं लङि रूपाणि तत्र वक्तव्यानि एवं खलु सत्यम् अध्यजिगांस्यता अध्यजिगांस्येताम् अध्यजिगांस्यन्ताम् अध्यजिगांस्यथाः अध्यजिगांस्येथाम् अध्यजिगांस्यध्वम् अध्यजिगांस्ये अध्यजिगांस्यावहै अध्यजिगांस्यामहि विधिनी अधिजिगांस्येत अधिजिगांस्येता अधिजिगांस्येयाताम् अधिजिगांस्येरन् अधिजिगांस्येथाः अधिजिगांस्येयाथाम् अधिजिगांस्येध्वम् अधिजिगांस्येय अधिजिगांस्येवहि अधिजिगांस्येमहि ततः लुङि अधिजिगांसिषीष्ट अधिजिगांसिषीयास्ताम् अधिजिगांसिषीरन् अधिजिगांसिषीष्ठाः अधिजिगांसिषीयास्थाम् अधिजिगांसिषीध्वम् अधिजिगांसिषीय अधिजिगांसिषीवहि अधिजिगांसिषीमहि ततः लुङि अध्यजिगांसिष्ट अध्यजिगांसिषाताम् अध्यजिगांसिषत अध्यजिगांसिष्ठाः अध्यजिगांसिषाथाम् अध्यजिगांसिध्वम् अध्यजिगांसिषि अध्यजिगांसिष्वहि अध्यजिगांसिष्महि ततः लृङि अध्यजिगांसिष्यत अध्यजिगांसिष्येताम् अध्यजिगांसिष्यध्वम् नैव पुनः वदामि प्रथमपुरुषे अध्यजिगांसिष्यत अध्यजिगांसिष्येताम् अध्यजिगांसिष्यत अध्यजिगांसिष्यथाः अध्यजिगांसिष्ये पुनः सम्यक् न उक्तवान् पुनः वदामि अध्यजिगांसिष्यत अध्यजिगांसिष्येताम् अध्यजिगांसिष्यन्त अध्यजिगांसिषथाः अध्यजिगांसिष्येथाम् अध्यजिगांसिष्यध्वम् अध्यजिगांसिष्ये अध्यजिगांसिष्यावहि अध्यजिगांसिष्यामहि एवम् अत्र रूपाणि भवन्ति इदानीम् अग्रे अध्यनगमांसनि इत्यत्र एव कश्चन परिष्कारः उच्यमानः अस्ति तथा इति अजादेश परिष्कारः नाम दलप्रयोजनवत् पश्यामः किं कथयति व्याख्याता किं कथयति आदौ तत् पश्यामः जिगंस्यते इति कथयति अस्तु आं तत्र मूले कथमारब्धम् इति पश्यामः अजादेशस्य उक्तेः गच्छतेर्नदीर्घः इति गच्छते नाम गम् धातुः गम्लु गतौ इति यः धातुः तस्य दीर्घः नास्ति अत्र कुतः यतोहि अध्यनगमांसनि इत्यत्र गम् धातुः कीदृशः ग्राह्यः सः अत्र अजादेशभूत एव ग्राह्य नाम इणः स्थाने वा आगतः स्यात् इण्वदिक् इत्यनेन इकः स्थाने वा इण्वदिकः इत्यनेन इकः स्थाने वा आगतः स्यात् शुद्धस्तु गम् धातुः गम्लु इति धातुः तस्य तु दीर्घः न भवति तत्र जिगंस्यते इत्येव भवति इति भावः एवं खलु तद् व्याख्याता कथयति गम्लु धातोः सन्नन्तात् कर्मणि तङिरूपं गमेरजादेशत्वाभावान्न दीर्घः इत्युच्यते
एवं खलु। तर्हि तत्र रूपाणि वदामः। जिगंस्यते जिगंस्येते जिगंस्यन्ते जिगंस्यसे जिगंस्येथे जिगंस्यध्वे जिगंस्ये जिगंस्यावहे जिगंस्यामहे। लिटि जिगंसान् चक्रे जिगंसान् चक्राते जिगंसान् चक्रिरे जिगंसान् चक्रिषे जिगंसान् चक्राथे जिगंसान् चक्रिध्वे जिगंसान् चक्रे जिगंसान् चक्रिवहे जिगंसान् चक्रिमहे। सम्यक्। कर्मणि रूपम् इदं वर्तते, अतः भुवः अनुप्रयोगे अत्र तदेव नाम आत्मनेपदत्वमेव भविष्यति। अतः जिगंसां बभूव जिगंसां बभूवे जिगंसां बभूवाते जिगंसां बभूविरे जिगंसां बभूविषे जिगंसां बभूवाथे जिगंसां बभूविड्वे जिगंसां बभूवे जिगंसां बभूविवहे जिगंसां बभूविमहे। सम्यक्। असिरिटि जिगंसा मासे जिगंसा मासाते जिगंसा मासिरे जिगंसा मासिषे जिगंसा मासाथे जिगंसा मासिड्वे जिगंसा मासे जिगंसा मासिवहे जिगंसा मासिवहे जिगंसा मासिमहे। लुटि जिगंसिता जिगंसितारौ जिगंसितारः जिगंसितासे जिगंसितासाथे जिगंसिताध्वे जिगंसिताहे जिगंसितास्वहे जिगंसितास्महे। ततः लृटि जिगंसिष्यते जिगंसिष्येते जिगंसिष्यन्ते जिगंसिष्यसे जिगंसिष्येथे जिगंसिष्यध्वे जिगंसिष्ये जिगंसिष्यावहे जिगंसिष्यामहे। ततः लोटि जिगंस्यतां जिगंस्येतां जिगंस्यन्तां जिगंस्यस्व जिगंस्येथां जिगंस्यध्वं जिगंस्ये जिगंस्यावहे जिगंस्यै जिगंस्यावहै जिगंस्यामहै। लङि अजिगंस्यता अजिगंस्येताम् अजिगंस्यन्ता अजिगंस्यथाः अजिगंस्येथाम् अजिगंस्यध्वम् अजिगंस्ये अजिगंस्यावहे अजिगंस्यामहे। विधिलिङि जिगंस्येता जिगंस्येयातां जिगंस्येरन् जिगंस्येथाः जिगंस्येयाथां जिगंस्येध्वम् जिगंस्येय जिगंस्येवहि जिगंस्येमहे। लुङि जिगंसिषीष्ट जिगंसिषीयास्तां जिगंसिषीरन् क्षन्तव्यः आशिलिङि जिगंसिषीष्ट जिगंसिषीयास्तां जिगंसिषीरन् जिगंसिषीष्ठाः जिगंसिषीयास्तां जिगंसिषीढ्वं जिगंसिषीय जिगंसिषीवहि जिगंसिषीमहि। अधुना लुङि अजिगंसिष्ट अजिगंसिषाताम् अजिगंसिषत अजिगंसिष्ठाः अजिगंसिषाताम् अजिगंसिढ्वम् अजिगंसिषि अजिगंसिष्वहि अजिगंसिष्महि। ततः लृङि अजिगंसिष्यत अजिगंसिष्येताम् अजिगंसिष्यन्त अजिगंसिष्यथाः अजिगंसिष्येथाम् अजिगंसिष्यध्वम् अजिगंसिष्ये अजिगंसिष्यावहि अजिगंसिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति सञ्जिगंसते इति समोगम्यरुच्छिभ्याम् इति अग्रे अत्र नाम समोपसर्गपूर्वकतया गम् धातोः आत्मनेपदत्वमेव भवति। अयं कर्मणि प्रयोगः नास्ति, अयं कर्तरिप्रयोगः एव वर्तते। सम्यक्। आम्। अत्रापि शुद्धः गम् धातुः इति कृत्वा सनि परतः अध्यनगमां सनि इति न प्रवर्तते। सम्यक्। अतः तत्र लटि सञ्जिगंसते सञ्जिगंसेते सञ्जिगंसन्ते सञ्जिगंससे सञ्जिगंसेथे सञ्जिगंसध्वे सञ्जिगंसे सञ्जिगंसावहे सञ्जिगंसामहे। लिटि तत्र आमन्तात् क्रियः अनुप्रयोगे सञ्जिगान् चक्रे सञ्जिगंसा एकक्षणं सञ्जिगंसान् चक्रे सञ्जिगंसान् चक्राते सञ्जिगंसान् चक्रिरे सञ्जिगंसान् चक्रिषे सञ्जिगंसान् चक्राथे सञ्जिगंसान् चक्रिध्वे सञ्जिगंसान् चक्रे सञ्जिगंसान् चक्रिवहे सञ्जिगंसान् चक्रिमहे। भुविलिटि अत्र अनुप्रयुक्तात् भुवः आत्मनेपदत्वं क्षन्तव्यः परस्मैपदत्वमेव भविष्यति, यतोहि अयं न कर्मप्रयोगः अयं कर्तृप्रयोगः। अस्तु सञ्जिगंसां बभूव सञ्जिगंसां बभूवतुः सञ्जिगंसां बभूवुः सञ्जिगंसां बभूविथ सञ्जिगंसां बभूवथुः सञ्जिगंसां बभूव सञ्जिगंसां बभूव सञ्जिगंसां बभूविव सञ्जिगंसां बभूविम। असिरिटि सञ्जिगंसा मास सञ्जिगंसा मासतुः सञ्जिगंसा मासुः सञ्जिगंसा मासिथ सञ्जिगंसा मासथुः सञ्जिगंसा मास सञ्जिगंसा मास सञ्जिगंसा मासिव सञ्जिगंसा मासिम।
ततः लुटि संजिगंसाते संजिगंसिता संजिगंसितारौ संजिगंसितारः संजिगंसितासे संजिगंसितासाथे संजिगंसिताध्वे संजिगंसिताहे संजिगंसितास्वहे संजिगंसितास्महे लृटि संजिगंसिष्यते संजिगंसिष्येते संजिगंसिष्यन्ते संजिगंसिष्यसे संजिगंसिष्येते संजिगंसिष्यध्वे संजिगंसिष्ये संजिगंसिष्यावहे संजिगंसिष्यामहे लोटि संजिगंसतां संजिगंसेतां संजिगंसन्तां संजिगंसस्व संजिगंसेथां संजिगंसध्वं संजिगंसे नैव संजिगंसै संजिगंसावहै संजिगंसामहै ततः तत्र आत्मनेपदपक्षे क्षन्तव्यः लङि समजिगंसत यतोहि समोपसर्गः अस्ति खलु अत्र समजिगंसत समजिगंसेतां समजिगंसन्त समजिगंसथाः समजिगंसेथां समजिगंसध्वं समजिगंसे समजिगंसावहि समजिगंसामहि विधिलिङि संजिगंसेत संजिगंसेयातां संजिगंसेरन् संजिगंसेथाः संजिगंसेयाथां संजिगंसेध्वं संजिगंसेया संजिगंसेवहि संजिगंसेमहि आशीर्लिङि संजिगंसि शीष्ट संजिगंसिषीयास्तां संजिगंसिषीरन् संजिगंसिषीष्ठाः संजिगंसिषीयास्थां संजिगंसिषीढ्वं संजिगंसिषीय संजिगंसिषीवहि संजिगंसिषीमहि ततः लुङि समजिगंसिष्ट समजिगंसिषातां समजिगंसिषत समजिगंसिष्ठाः समजिगंसिषाथां समजिगंसिढ्वं समजिगंसिषि समजिगंसिष्वहि समजिगंसिष्महि एवं खलु लुङि लृङि समजिगंसिष्यत समजिगंसिष्येतां समजिगंसिष्यन्त समजिगंसिष्यथाः समजिगंसिष्येथां समजिगंसिष्यध्वं समजिगंसिष्ये समजिगंसिष्यावहि समजिगंसिष्यामहि इति इमानि अत्र रूपाणि भवन्ति ततः इदानीम् अग्रे कश्चन विशेषः उच्यते अध्ययने इति धातोः सन्दर्भे सूत्रमारभ्यते इङश्च समीचीनं सनि च इत्यतः साक्षात् अग्रिममेव सूत्रमिदं भवति सूत्रे इङः इति पञ्चम्यन्तं पदं पञ्चमीविभक्तेः एकवचनान्तं भवति च इति तु अव्ययं भवति एवं खलु तत्र व्याख्याता कथयति गमिः स्यात् सनि इति मूले सूत्रार्थः कृतः किल इङः गमिः स्यात् सनि पूर्वम् अस्माभिः इणः स्थाने गमि इति आदेशः कृतः सनि च इत्यनेन इण्वदिकः इति साहाय्येन अधि उपसर्गपूर्वकस्य इक् नाम इक् इति धातोः स्थाने अपि अस्माभिः गमि इति आदेशः कृतः ततश्च अधुना इङ् अध्ययने अयमपि अधिपूर्वकतयैव गृह्यते अस्यापि गमि इति आदेशो भवति समीचीनं कथयति कुतः अयम् अर्थः लभ्यते व्याख्यातः कथयति इणौ अमिरबोधने इत्यतः नाम ततः गमिः इति अनुवर्तते सनि इत्यतश्च तदनुवृत्तेरिति भावः सनि च इत्यतः च सनि इति अनुवर्तते इति भावः कथयति इङोङित्वात् पूर्ववत्सनः इति तं नाम आत्मनेपदप्रत्ययः एव अत्र भविष्यति परस्मैपदेषु इत्युक्तेर्नेट् नाम गमेरिट् परस्मैपदेषु इति तेनैव तत्र इडागमः नाम परस्मैपदेषु परेषु एव इडागमः भवति नान्यथा इति उच्यते अयं तु परस्मैपदविषयः न अयं तु आत्मनेपदविषयः अतः प्रकृते तु इट् न भवति कथयति अध्यनगमांसनि इति दीर्घिति भावः तेन दीर्घः भवत्येव इति अतः कः तत्र प्रयोगः इति चेत् अधिजिगांसते इति तदेव अधिजिगांस इति धातुः सिद्धः भवति अतः तस्य अत्र इदं रूपम् उच्यते रूपाणि सर्वेषु लकारेषु वदामः आदौ तत्र लटि अधिजिगांसते अधिजिगांसेते अधिजिगांसन्ते अधिजिगांससे अधिजिगांसेथे अधिजिगांसध्वे अधिजिगांसे अधिजिगांसावहे अधिजिगांसामहे लिटि आमन्तात् क्रियः अनुप्रयोगे
अधिजिगांसाञ्चक्रे अधिजिगांसाञ्चक्राते अधिजिगांसाञ्चक्रिरे अधिजिगांसाञ्चक्रिषे अधिजिगांसाञ्चक्राथे अधिजिगांसाञ्चक्रिड्वे अधिजिगांसाञ्चक्रे अधिजिगांसाञ्चक्रिबहे अधिजिगांसाञ्चक्रिमहे भूलिटि अधिजिगांसां बभूव अधिजिगांसां बभूवतुः अधिजिगांसां बभूवुः अधिजिगांसां बभूविथ अधिजिगांसां बभूवथुः अधिजिगांसां बभूव अधिजिगांसां बभूव अधिजिगांसां बभूविव अधिजिगांसां बभूविम एवं खलु लुटि अधिजिगांसा मास अधिजिगांसा मासतुः अधिजिगांसा मासुः एवं किल अधिजिगांसा मासिथ अधिजिगांसा मासथुः अधिजिगांसा मास अधिजिगांसा मास अधिजिगांसा मासिव अधिजिगांसा मासिम ततः लुटि अधिजिगांसिता अधिजिगांसितारौ अधिजिगांसितारः अधिजिगांसितासे अधिजिगांसितासाथे अधिजिगांसिताद्वे अधिजिगांसिताहे अधिजिगांसितास्वहे अधिजिगांसितास्महे कोऽर्थः तदेव नाम अधिजिगांसते कोऽर्थः अध्येतुम् इच्छति इत्यर्थः अस्तु लुटि मध्यमपुरुषे अधिजिगांसितासे अधिजिगांसितासाथे अधिजिगांसिताद्भे अधिजिगांसिताहे अधिजिगांसितास्महे अस्तु लृटि अधिजिगांसिष्यते अधिजिगांसिष्येते अधिजिगांसिष्यन्ते अधिजिगांसिष्यसे अधिजिगांसिष्येते अधिजिगांसिष्यद्वे अधिजिगांसिष्ये अधिजिगांसिष्यावहे अधिजिगांसिष्यामहे लोटि अधिजिगांसताम् अधिजिगांसेताम् अधिजिगांसन्ताम् अधिजिगांसस्व अधिजिगांसेथाम् अधिजिगांसध्वम् अधिजिगांसे अधिजिगांसै अधिजिगांसावहै अधिजिगांसामहै लङि अध्यजिगांसता अध्यजिगांसताम् अध्यजिगांसन्ता अध्यजिगांसथाः अध्यजिगांसथा नैव पुनः वदामि अध्यजिगांसता अध्यजिगांसताम् अध्यजिगांसत् एवम् अध्यजिगांसताम् अध्यजिगांसन्ताम् अध्यजिगांसथाः अध्यजिगांसेथाम् प्रथमपुरुषेपि अध्यजिगांसेत्ताम् इति भवेत् खलु अध्यजिगांसेथाम् अध्यजिगांसध्वम् अध्यजिगांसे अध्यजिगांसावहि अध्यजिगांसामहि एवम् ततः अग्रे विधिलिङ्लकारः अधिजिगांसेता अधिजिगांसेयाता एवम् अधिजिगांसेयाताम् अधिजिगांसेरन् अधिजिगांसेथाः अधिजिगांसेयाताम् अधिजिगांसेध्वम् अधिजिगांसेया अधिजिगांसेवहि अधिजिगांसेमहि लृङि अधिजिगांसिक्षीष्ट अधिजिगांसिषीयास्ताम् अधिजिगांसिषीरन् अधिजिगांसिषीष्ठाः अधिजिगांसिषीयास्ताम् अधिजिगांसिषीढ्वम् अधिजिगांसिषीय अधिजिगांसिषीवहि अधिजिगांसिषीमहि इति आशीलिङ्गि खलु लुङि अधुना अध्यजिगांसिष्ट अध्यजिगांसिषाताम् अध्यजिगांसिषत अध्यजिगांसिष्ठाः अध्यजिगांसिषाताम् अध्यजिगांसिष्ठ्वम् अध्यजिगांसिषि अध्यजिगांसिष्वहि अध्यजिगांसिष्महि लृङि अध्यजिगांसिष्यत अध्यजिगांसिष्येताम् अध्यजिगांसिष्यन्ताम् अध्यजिगांसिष्यथाः अध्यजिगांसिष्येताम् अध्यजिगांसिष्यध्वम् अध्यजिगांसिष्ये अध्यजिगांसिष्यावहि अध्यजिगांसिष्यामहि इति इमानि अत्र रूपाणि भवन्ति तर्हि इङ् अध्ययने इत्यस्य सन्नन्ते अस्माभिः विशेषः दृष्टः सन्नन्तं रूपम् अधिजिगांसते इति भवति गम्लु इति धातुः यः तस्य तु सन्नन्तं एवं जिगंस्यते इति कर्मणि कर्माभावे कर्तरि जिगंसते इति वा अथवा सञ्जिगंसते नैव आत्मनेपदत्वं तु जिगंसते इत्यत्र नाम सम उपसर्गपूर्वकतयैव सम उपसर्गपूर्वकत्वं यदि नास्ति तर्हि तु पूर्वोत्सनः इति क्रियते यदि तर्हि जिगंसति इति भवेत् खलु गच्छति इत्येतस्य तदपि विचारणीयमत्र वा न वा अपि च इणगतौ इति धातोः तु जिगमिषति इति भवति इण्वदिक् इति इक् धातोः च तत्र अधिजिगमिषति इति भवति अतः अत्र ईषद्भेदः अस्ति रूपेषु क्वचित् अर्थे अपि अतः तद् बुद्धौ स्थापनीयं भवेत् एवं किल गम् धातुः यः अस्ति
मूलतः तस्य जिगंसति इति भवेत्, एवं खलु? तत्र जिगमिषति इति न कथनीयं, जिगंसति इति। जिगमिषति तु इणधातोः रूपं वर्तते, यस्य स्थाने गमिति आदेशः जातः भवति, वा न वा? न, परन्तु तत्र जिगंसति एवं सत्यं सत्यं सत्यं, यतो हि अजादेशस्य गमेः एव खलु दीर्घः, सत्यं सत्यम्, अतः जिगंसति इत्यपि अत्र अवधेयम्। समीचीनं। समूपसर्गपूर्वकात् गम् धातुः तु अर्थान्तरं गच्छति, आत्मनेपदत्वं च तत्र भवति, समोगम्युर्चिभ्याम् इत्यादि अग्रे पठिष्यते। भवतु नाम, येन अग्रे कः विशेषः उच्यमानः अस्ति तं विशेषं पश्यामः। इदानीम् उकारोपधाः ये धातवः, इकारोपधाश्च ये धातवः भवन्ति, तेषां सन्दर्भे विशिष्टेषु केषुचिन् निमित्तेषु तत्र क्त्वा प्रत्ययस्य सन् प्रत्ययस्य च विकल्पेन कित्वा भावः उच्यमानः अस्ति, यदि सः क्त्वा प्रत्ययः सन् प्रत्ययः सेट् भवति तर्हि तत्र दिद्युतिषते, दिद्योतिषते इत्यादीनि लक्ष्याणि, नाम इत्यादीनि उदाहरणानि वर्तन्ते। तेषाम् उदाहरणानां सिद्ध्यर्थम् इदं सूत्रम् अधुना अग्रे अस्माभिः पठनीयं वर्तते। व्याख्याता इङ्गितं करोति, रलो क्त्वासनाविति आदौ सूत्रार्थं पश्यामः, पठामः। रलो व्युपधाद्धलादेः संश्च इत्यस्ति। समीचीनं। सूत्रस्य पदच्छेदः, पदपरिचयः आदौ सम्प्राप्यः। सूत्रे कति पदानि सन्ति आदौ इदं द्रष्टव्यं। तत्र रलः इति एकं पदं वर्तते। पदमिदं पञ्चमी विभक्तेः एकवचनान्तं भवति। ततः व्युपधात् इति अग्रिमं पदं भवति, इदमपि पञ्चमी विभक्तेः एकवचनं भवति। हलादेः इत्यपि पञ्चम्यन्तम् एकवचने, रलो व्युपधाद्धलादेः सन् इति प्रथमान्तं, च इति च अव्ययं भवति। समीचीनं। तत्र व्युपधात् इत्येतस्य विशिष्टः कश्चन विग्रहः वर्तते। सः विग्रहः स्पष्टप्रतिपत्त्यर्थं मूले एव ग्रन्थकारेण उच्यमानः वर्तते। किं कथयति? उश्च इश्च वी। समीचीनम्। उश्च इश्च वी ते उपधेयस्य। सः कः? व्युपधः। सः व्युपधः, बहुव्रीहिः। आदौ इतरेतरयोगद्वन्द्वः, तदनन्तरं बहुव्रीहिः। नाम इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिः एषः वर्तते। ते उपधेयस्य तस्मात् हलादेः, तस्मात् व्युपधात् इति भावः। किञ्च किमुच्यते? हलादेः, सः व्युपधः हलादिः अपि स्यात्, एवं खलु? तस्य आदौ हल् स्यात्, हलादेः। किञ्च किमुच्यते? रलन्तात् परौ, रलः इत्यपि सूत्रे एव अस्ति खलु? रलः इति पञ्चमी तत्र उक्ता खलु? रलन्तात् परौ, तत्र रल् प्रत्याहारः, हयवर् रेफादारभ्य लकारेण प्रत्याहारः साध्यते, एवं खलु? ततः रलन्तात् परौ, तर्हि कीदृशः अपेक्षितः सः धातुः? व्युपधः अपेक्षितः, हलादिः अपेक्षितः, रलन्तः च अपेक्षितः। त्रीणि निमित्तानि सन्ति। ततः परौ क्त्वा सनौ, नाम ततः परः यदि क्त्वा प्रत्ययः सन् वा प्रत्ययः विहितः वर्तते, अपि च कीदृशः भवेत् सः क्त्वा? स च सन्, अग्रे उक्तं सेटौ, नाम सः क्त्वा सेट्, सः सञ्च सेट् भवेत्।
वा कितौ स्तः विकल्पेन कितौ भवतः इति। तर्हि त्वा सनु इति अर्थः कुतः लभ्यते तद्व्याख्याता कथयति। चकारेण पोङः क्त्वा च इत्यतः क्त्वायाः अनुकर्षादिति भावः। नाम क्त्वा इत्येतस्य अत्र अनुकर्षणं क्रियते। सन्तु प्रकृतसूत्रे अस्ति एवं किल। सेटाविति नाम सेटौ इति अर्थः कुतः लभ्यते तद्व्याख्याता कथयति। नक्त्वा सेट् तदनुवृत्तेरिति भावः। सेट् इत्येतस्य विभक्तिविपरिणामः भवति। वा न वा अग्रे उक्तं वा कितौ स्तः इत्युक्तं खलु। वा कितौ इति नाम वा इति अर्थः कुतः आयातः। कित् इत्यपि अर्थः कुतः कितौ इत्यपि अर्थः कुतः आयातः तदपि कथयति। नोपधात्थभान्ताद्वा इत्यतः तु वा इत्यनुवर्तते। अग्रे कथयति असंयोगात् लिट्कित् नाम इत्यतः कित् अनुवर्तते। कथयति इत्यतश्च तदनुवृत्तेरिति भावः इत्यतः तौ अनुवर्तेते इत्युच्यते। एवं खलु। ततः आम् अग्रे तत्र कः विशेषः उच्यते इति पश्यामः। साक्षात् उदाहरणं दीयते। उदाहरणे सूत्रस्य सङ्गमनं कर्तव्यं। कित्करणस्य फलं तु गुणादिनिषेधः भवत्येव। लघुपदगुणः निषिध्यते उदाह्रियते। दिद्युत्तिषते एवं किल। परन्तु तत्र रूपस्य कथनात् पूर्वं सम्प्रसारणविषयः अपि तत्र मूले स्मारितः वर्तते। द्युतिस्वाप्यो सम्प्रसारणं सूत्रमिदं पूर्वम् अस्माभिः पठितं वर्तते। एवं किल। नाम द्युतधातुः ण्यन्तः च स्वपयः धातुः तत्र सम्प्रसारणं भवति इति पूर्वं पठिता व्यवस्था अत्र स्मारिता वर्तते। समीचीनं। व्याख्याता कथयति वाक्यतु अस्तु कथयति द्युतदीप्तौ अनुदात्तेत् यः धातुः अत्र स्वीक्रियमाणः वर्तते। कस्मिन् गणे पठितः अयं धातुः इति चेत् भवादिगणे पूर्वं पठितः वर्तते। कथयति अनुदात्तेत् भवति। सम्यक्। सनि द्वित्वे नाम सन्नादौ विधीयते केन धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यनेन का स्थितिः जायते। द्युत् सन् द्वित्वे कित्वात् द्युतिस्वाप्योः इति अभ्यासस्य सम्प्रसारणे इदानीं नाम तत्र निमित्तानि कानि आसन् तदपि अस्माभिः स्मर्तव्यं खलु। द्युतिस्वाप्योः सम्प्रसारणं किमुच्यते। तत्र वस्तुतः कौमुद्यां तु अनयोः अभ्यासस्य सम्प्रसारणं स्यात्। तत्र काशिकायामपि तदेव उक्तमस्ति। नाम कित्परकत्वमपेक्षितमिति तु नास्ति। परन्तु व्याख्याता किं कथयति सनि द्वित्वे कित्वात् द्युतिस्वाप्योः सम्प्रसारणं नाम प्रकृते सम्प्रसारणं भवति इति। परन्तु प्रकृते वस्तुतः एषः सनि परतः धातोः द्वित्वं कथयन्नस्ति खलु। तर्हि द्वित्वम् आदौ कुर्मः सम्प्रसारणं पश्चात् कुर्मः। द्वित्वे सति का स्थितिः जाता। द्युत् सा एवं खलु। इडागमः अपि भविष्यति सनः द्युत् इस अनुदात्तेत् वर्तते। अनुदात्तस्तु नास्ति खलु धातुः एवं खलु। अनुदात्तेत्वधर्मः भिन्नः अनुदात्तधर्मः भिन्नः। अनुदात्तः चेत् तस्मिन्नेव तिष्ठति। अनुदात्तेत् चेत् स्वरः तत्र सः तु गच्छति इति संज्ञां सम्प्राप्य इति वयं सुष्ठु पूर्वं ज्ञातवन्तः स्मः। अस्तु द्युत् इस। तदनन्तरं प्रकृते
द्वित्वे कित्वात् द्युतिस्वाप्योः नाम कित्वं कारणं मन्वानः अस्ति एषः द्युतिस्वाप्योः सम्प्रसारणम् इत्यत्र अन्यदपि कारणं स्यात् वा इति पश्यामः कथयति इति अभ्यासस्य सम्प्रसारणे एवं किल तत्र आम् अभ्यासस्य सम्प्रसारणं क्रियते इत्यपि विशेषः अस्ति तर्हि अभ्यासे यकारः अस्ति तस्य स्थाने इ इति सम्प्रसारणं भवति एवं खलु तस्मात् परतः विद्यमानः उकारः सम्प्रसारणाच्च इरूपमेव गृह्णाति का स्थितिः आयात दित् दित् द्युत् इस इति आयात सम्यक् पूर्वरूपे सनः कित्वात् लघुपदगुणः इति भावः एवं सनः कित्वम् अस्ति केन वर्तते कित्वं रलो विबुधाद्धलादेः संश्च कुतः द्युत् इति धातुः व्युपधः वर्तते उकारः उपधायाम् उपधः अस्ति तस्य किञ्च हलादिः वर्तते किञ्च रलन्तः वर्तते अतः ततः परतः विद्यमानस्य सनः विकल्पेन कित्वं कित्वपक्षे अस्माभिः चर्चा क्रियमाणा अस्ति सम्यक् कित्वात् सनः लघुपदगुणः इति भावः एवं किल अग्रे कथयति सनः कित्वा भावे आह नाम सनः कित्वं यस्मिन् पक्षे न भवति तस्मिन् पक्षे कथयति अस्तु तद् अग्रे भविष्यति वयं तर्हि क्व प्राप्ताः रूपसिद्धौ दित् द्युस् इस हलादिशेषः दि द्युत् इस दित्युतिस षत्वं दिद्युतिष इति धातुः अत्र सिद्धः भवति समीचीनम् अनुदात्तेत् अयं धातुः वर्तते इति कृत्वा अनुदात्तङ्गित आत्मनेपदम् इति फलम् अतः आत्मनेपदपक्षे पूर्वत्सनः इति पुरस्कृत्य आत्मनेपदपक्षे एव अत्र प्रत्ययाः भविष्यन्ति नाम आत्मनेपदपक्षे एव रूपाणि अत्र भविष्यन्ति अतः तानि वदामः दिद्युतिष इति सन्नन्तस्य धातोः लटि दिद्युतिषते दिद्युतिषेते दिद्युतिषन्ते दिद्युतिषसे दिद्युतिषेथे दिद्युतिषध्वे दिद्युतिषे दिद्युतिषावहे दिद्युतिषामहे लिटि आमन्तात् क्री दिद्युतिषाञ्चक्रे दिद्युतिषाञ्चक्राते दिद्युतिषाञ्चक्रिरे दिद्युतिषाञ्चक्रे चकृषे दिद्युतिषाञ्चक्राथे दिद्युतिषाञ्चक्रिड्वे दिद्युतिषाञ्चक्रे दिद्युतिषाञ्चक्रिवहे दिद्युतिषाञ्चक्रिमहे समीचीनं ततः भुविलिटि दिद्युतिषां बभूव दिद्युतिषां बभूवतुः दिद्युतिषां बभूवुः दिद्युतिषां बभूविथ दिद्युतिषां बभूवथुः दिद्युतिषां बभूव दिद्युतिषां बभूव दिद्युतिषां बभूविव दिद्युतिषां बभूविम असिरिटि दिद्युतिषामास दिद्युतिषामासतुः दिद्युतिषामासुः दिद्युतिषामासिथ दिद्युतिषामासतुः दिद्युतिषामास दिद्युतिषामास दिद्युतिषामासिव दिद्युतिषामासिम समीचीनं ततः तत्र लुटि दिद्युतिषिता दिद्युतिषितारौ दिद्युतिषितारः दिद्युतिषितास्ये दिद्युतिषितासाथे दिद्युतिषिताध्वे दिद्युतिषिताध्वे दिद्युतिषि नैव दिद्युतिषि एवम् उत्तमपुरुषः वदामि दिद्युतिषिताहे दिद्युतिषितास्वहे दिद्युतिषितास्महे ततः लृटि दिद्युतिशिष्यते दिद्युतिशिष्येते दिद्युतिशिष्यन्ते दिद्युतिशिष्यसे दिद्युतिशिष्येथे दिद्युतिशिष्यध्वे दिद्युतिशिष्ये दिद्युतिशिष्यावहे दिद्युतिशिष्यामहे समीचीनं ततः लोटि दिद्युतिषतां दिद्युतिषेतां नैव सम्यक् दिद्युतिषन्तां दिद्युतिषस्व दिद्युतिषेत्थां दिद्युतिषध्वं दिद्युतिषै दिद्युतिषावहै दिद्युतिषामहै एवं खलु ततः लङि
तत्र अदिद्युतिषत, अदिद्युतिषेताम्, अदिद्युतिषत, अदिद्युतिषन्त, मध्यमपुरुषे अदिद्युतिषथाः, अदिद्युतिषेथाम्, अदिद्युतिषध्वम्, उत्तमपुरुषे अदिद्युतिषे, अदिद्युतिषावहि, अदिद्युतिषामहि। समीचीनं। ततः विधिलिङ्गि दिद्युतिषेत, दिद्युतिषेयातां, दिद्युतिषेरन्, दिद्युतिषेथाः, दिद्युतिषेयाथां, दिद्युतिषेध्वं, दिद्युतिषेय, दिद्युतिषेवहि, दिद्युतिषेमहि। आशीर्लिङ्गि विधिलिङ्गि उक्तानि। आशीर्लिङ्गि दिद्युतिशिशीष्ट, दिद्युतिशिशियास्तां, दिद्युतिशिशिरन्, दिद्युतिशिशिष्ठाः, दिद्युशिशियास्थां, दिद्युशिशिषीढ्वं, दिद्युशिशिषीय, दिद्युशिशिषीवहि, दिद्युषि पुनः वदामि दिद्युतिशीशीय, दिद्युतिशिशीय, शीवहि, दिद्युतिशिशीमहि। एवं खलु इति चिन्तयामि। अस्तु, अग्रे सनः कित्वा भावे आह व्याख्याता कथयति। दिद्योतिषते, तत्र तु लघुपदगुणः भविष्यत्येव खलु कथयति। पूर्वोत्सनः इत्यात्मनेपदम्, आं तत्तु वयम् आचरन्तः स्मः एव। अस्तु तर्हि आम्, तत्र लटि दिद्योतिषते, दिद्योतिषेते, दिद्योतिषन्ते, दिद्योतिषते, दिद्योतिषेथे, दिद्योतिषध्वे, दिद्योतिषे, दिद्योतिषावहे, दिद्योतिषामहे। लिटि दिद्योतिषाञ्चक्रे, दिद्योतिषाञ्चक्रिरे, क्षन्तव्य दिद्योतिषाञ्चक्राते, दिद्योतिषाञ्चक्रिरे, दिद्योतिषाञ्चक्रे, दिद्योतिषाञ्चक्र मध्यमपुरुषे वदनस्मि खलु। दिद्योतिषाञ्चकृषे, दिद्योतिषाञ्चक्राथे, दिद्योतिषाञ्चक्रिड्वे, उत्तमपुरुषे दिद्योतिषाञ्चक्रे, दिद्योतिषाञ्चक्रुवहे, दिद्योतिषाञ्चक्रिमहे, बहुविलिटि। दिद्योतिषां बभूव, दिद्योतिषां बभूवतुः, दिद्योतिषां बभूवुः, दिद्योतिषां बभूविथ, दिद्योतिषां बभूवथुः, दिद्योतिषां बभूव, दिद्योतिषां बभूव, दिद्योतिषां बभूविव, दिद्योतिषां बभूविम। असिलिटि दिद्योतिषामास, दिद्योतिषामासतुः, दिद्योतिषामासुः, दिद्योतिषामासिथ, दिद्योतिषामासथुः, दिद्योतिषामास, दिद्योतिषामास, दिद्योतिषामासिव, दिद्योतिषामासिम। ततः लुटि दिद्योतिषिता, दिद्योतिषितारौ, दिद्योतिषितारः, दिद्योतिषितासि, दिद्योतिषितास्थः, दिद्योतिषितास्थः, दिद्योतिषितास्मि, दिद्योतिषितास्वः, दिद्योतिषितास्मः। क्षन्तव्यः, आत्मनेपदपक्षे एव रूपाणि खलु भवन्ति। अतः दिद्योतिषितासे, दिद्योतिषितासाथे, दिद्योतिषिताद्वे, दिद्योतिषिताहे, दिद्योतिषितास्वहे, दिद्योतिषितास्महे। लृटि दिद्योतिशिष्यते, दिद्योतिशिष्येते, दिद्योतिशिष्यन्ते, दिद्योतिशिष्यसे, दिद्योतिशिष्येथे, दिद्योतिशिष्यद्वे, दिद्योतिशिष्ये, दिद्योतिशिष्यावहे, दिद्योतिशिष्यामहे। ततः लुटि दिद्योतिषतां, दिद्योतिषेतां, दिद्योतिषन्तां, दिद्योतिषस्व, दिद्योतिषेथां, दिद्योतिषध्वं, दिद्योतिषै, दिद्योतिषावहै, दिद्योतिषामहै। लङि अदिद्योतिषत, अदिद्योतिषेताम्, अदिद्योतिषन्त, अदिद्योतिषथाः, अदिद्योतिषेथाम्, अदिद्योतिषध्वम्, अदिद्योतिषे, अदिद्योतिषावहि, अदिद्योतिषामहि। इति दिद्योतिषेत, दिद्योतिषेतां, दिद्योतिषन्त, दिद्योतिषेथाः, दिद्योतिषेथां, दिद्योतिषध्वं, दिद्योतिषे, दिद्योतिषावहे, दिद्योतिषामहे। क्षन्तव्यः, दिद्योतिषेय, दिद्योतिषेवहि, दिद्योतिषेमहि। एवं किल। आशीर्लिङ्गि दिद्योतिशिशिष्ट, दिद्योतिशिशियास्तां, दिद्योतिशिशिरन्, दिद्योतिशिशिष्ठाः, दिद्योतिशिशियास्थां, दिद्योतिशिशिध्वं, दिद्योतिशिशीय, दिद्योतिशिशीवहि, दिद्योतिशिशीमहि। लुङि अदिद्योतिशिष्ट, अदिद्योतिशिषाताम्, अदिद्योतिशिषत,
अदिद्योतिशिष्ठाः अदिद्योतिशिषाथाम् अदिद्योतिषिध्वम् अदिद्योतिशिषि अदिद्योतिशिष्वहि अदिद्योतिशिष्महि। ततः लृङि अदिद्योतिशिष्यत अदिद्योतिशिष्यत अदिद्योतिशिष्येताम् अदिद्योतिशिष्यन्त अदिद्योतिशिष्यथाः अदिद्योतिशिष्येथाम् अदिद्योतिशिष्यध्वम् अदिद्योतिशिष्ये अदिद्योतिशिष्यावहि अदिद्योतिशिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे एषः तु द्युत् इति धातुः गृहीतः खलु। उदुपधायाः उदाहरणं दृष्टम्। इदानीम् उदुपधायाः उदाहरणेष्वेव अग्रिमः अपि धातुः कश्चन स्वीक्रियमाणः अस्ति, रुच इति। रुच दीप्तौ अभिप्रीतौ च इति भ्वादिगणे धातुः पठितः आसीत्। तदीयानि रूपाणि अत्र उच्यमानानि सन्ति। व्याख्याता तु साक्षात् दलप्रयोजनचर्चां करिष्यति। वयं मूले प्रदत्तानि रूपाणि कथयामः आदौ। एवं खलु, यतोहि सूत्रक्रमः अपि सः एव अस्ति खलु। सूत्रे आदौ वकारः अस्ति, अनन्तरम् इकारः अस्ति, अत एव नैव उकारः अस्ति, अनन्तरम् इकारः अस्ति, अत एव उश्च इश्च वी इति तत्र उक्तम्। अतः उकारोपधस्य उदाहरणद्वयं, ततः इकारोपधस्य उदाहरणद्वयं च अग्रे पश्चात् दास्यति। अस्तु, इकारोपधस्य तु प्रायः एकमेव कथयन्नस्ति, भवतु नाम। तर्हि रुच धातोः सन् इडागमः रोचितुमिच्छति इति भवति तत्र। धातोः द्वित्वं भवति। रुचरुचस रुरुचस इडागमः रुरुच इस रुरुचिस षत्वं रुरुचिष। तदेव रुरुच इस इत्यवस्थायां तत्र रलोव्यवधाद्धलादेः संश्च इत्यनेन सूत्रेण सेटः सन् सेट् सन् वा कित्वं प्राप्नोति। अतः कित्वपक्षे प्रकृते लघुपदगुणः न भवति। अतः रुरुचिष इत्येव भवति। रुरोचिष इति तु कित्वाभावपक्षे भवति। सम्यक्। अत्रापि पूर्वोत्सनः इत्यनेन आत्मनेपदत्वं भवति। अतः लटि रुरुचिषते रुरुचिषेते रुरुचिषन्ते रुरुचिषसे रुरुचिषेथे रुरुचिषध्वे रुरुचिषे रुरुचिषावहे रुरुचिषामहे। लिटि रुरुचिषाञ्चक्रे रुरुचिषाञ्चक्राते रुरुचिषाञ्चक्रिरे रुरुचिषाञ्चक्रिषे रुरुचिषाञ्चक्रे मध्यमपुरुषे पुनः वदामि। रुरुचिषाञ्चक्रिषे रुरुचिषाञ्चक्राथे नैव सत्यं, लिटि एव पुनः वदामि, अहं भ्रान्तः, क्षन्तव्यः। रुरुचिषाञ्चक्रे रुरुचिषाञ्चक्राते रुरुचिषाञ्चक्रिरे रुरुचिषाञ्चक्रिषे रुरुचिषाञ्चक्राथे रुरुचिषाञ्चक्रिड्वे रुरुचिषाञ्चक्रे रुरुचिषाञ्चक्रुवहे रुरुचिषाञ्चक्रिमहे। भुवि लिटि रुरुचिषां बभूव रुरुचिषां बभूवतुः रुरुचिषां बभूवुः रुरुचिषां बभूविथ रुरुचिषां बभूवत्थुः रुरुचिषां बभूव रुरुचिषां बभूव रुरुचिषां बभूविव रुरुचिषां बभूविम। असिरिटि रुरुचिषामास रुरुचिषामासतुः रुरुचिषामासुः रुरुचिषामासिथ रुरुचिषामासथुः रुरुचिषामास रुरुचिषामास रुरुचिषामासिव रुरुचिषामासिम। ततः लुटि रुरुचिषिता रुरुचिषितारौ रुरुचिषितारः रुरुचिषितासे रुरुचिषितासाथे रुरुचिषिताध्वे रुरुचिषिताहे रुरुचिषितास्वहे रुरुचिषितास्महे। लृटि रुरुचिषिष्यते एवं किल। रुरुचिशिष्यते रुरुचिशिष्येते रुरुचिशिष्यन्ते रुरुचिशिष्यसे रुरुचिशिष्येथे रुरुचिशिष्यध्वे रुरुचिशिष्ये रुरुचिशिष्यावहे रुरुचिशिष्यामहे। लोटि
रुरुचिषताम् एवं खलु रुरुचिषेतां रुरुचिषन्तां रुरुचिषस्व रुरुचिषेथां रुरुचिषध्वं रुरुचिषेयि रुरुचिषावहै रुरुचिषामहै लङि अरुरुचिषत अरुरुचिषेताम् अरुरुचिषन्त अरुरुचिषथाः अरुरुचिषेथाम् अरुरुचिषध्वम् अरुरुचिषे अरुरुचिषावहि अरुरुचिषामहि विधिलिङि रुरुचिषेत रुरुचिषेयातां रुरुचिषेरन् रुरुचिषेथाः रुरुचिषेयाथां रुरुचिषेध्वं रुरुचिषेय रुरुचिषेवहि रुरुचिषेमहि ततः आशीर्लिङ्गि रुरुचिशीशिष्ट रुरुचिशिशीयास्तां रुरुचिशिशीरन् रुरुचिशिशीष्ठाः रुरुचिशिशीयास्थां रुरुचिशिशीध्वं रुरुचिशिशीय रुरुचिशिशीवहि रुरुचिशिशीमहि लुङि अरुरुचिशिष्ट अरुरुचिशिषाताम् अरुरुचिशिषन्त नैव अरुरुचिशिषत अरुरुचिशिष्ठाः अरुरुचिशिषाथाम् अरुरुचिशिध्वम् अरुरुचिशिशीय नैव अरुरुचिशिष्वहि अरुरुचिशिष्महि एवं खलु लृङि अरुरुचिशिष्यत अरुरुचिशिष्येताम् अरुरुचिशिष्यन्त अरुरुचिशिष्यथाः अरुरुचिशिष्येथाम् अरुरुचिशिष्यध्वम् अरुरुचिशिष्ये अरुरुचिशिष्यावहि अरुरुचिशिष्यामहि समीचीनम् ततः तत्र आम् लघुपदगुणाभावपक्षे क्षन्तव्य लघुपदगुणपक्षे लघुपदगुणः कस्मिन् पक्षे भवति यस्मिन् पक्षे अस्य सेटः सनः कित्वन्न भवति केन रलो विबुधाद्धलादेः संश्च इत्यनेन इति भावः तत्र लघुपदगुणः भविष्यति अतः रुरोचिष इति तत्र धातुः सम्पत्स्यते तस्य लटि रुरोचिषते रुरोचिषेते रुरोचिषन्ते रुरोचिषसे रुरोचिषेथे रुरोचिषध्वे रुरोचिषे रुरोचिषावहे रुरोचिषामहे लिटि रुरोचिषाञ्चक्रे रुरोचिषाञ्चक्राते रुरोचिषाञ्चक्रिरे रुरोचिषाञ्चक्रुषे रुरोचिषाञ्चक्राथे रुरोचिषाञ्चक्रिड्वे रुरोचिषाञ्चक्रे रुरोचिषाञ्चक्रुवहे रुरोचिषाञ्चक्रिमहे भुविरिटि रुरोचिषां बभूव रुरोचिषां बभूवतुः रुरोचिषां बभूवुः रुरोचिषां बभूविथ रुरोचिषां बभूवथुः रुरोचिषां बभूव रुरोचिषां बभूव रुरोचिषां बभूविव रुरोचिषां बभूविम असिलिटि रुरोचिषामास रुरोचिषामासतुः रुरोचिषामासुः रुरोचिषामासिथ रुरोचिषामासथुः रुरोचिषामास रुरोचिषामास रुरोचिषामासिव रुरोचिषामासिम लुटि रुरोचिषिता रुरोचिषितारौ रुरोचिषितारः रुरोचिषितासे रुरोचिषितासाथे रुरोचिषिताध्वे रुरोचिषिताहे रुरोचिषितास्वहे रुरोचिषितास्महे लृटि रुरोचिशिष्यते रुरोचिशिष्येते रुरोचिशिष्यन्ते रुरोचिशिष्यसे रुरोचिशिष्येथे रुरोचिशिष्यध्वे रुरोचिशिष्ये रुरोचिशिष्यावहे रुरोचिशिष्यामहे रुरोचिशिष्यामहे लोटि रुरोचिषतां रुरोचिषेतां रुरोचिषन्तां रुरोचिषस्व रुरोचिषेथां रुरोचिषध्वं रुरोचिषे रुरोचिषावहे नैव रुरोचिषै रुरोचिषावहै रुरोचिषामहै लङि अरुरोचिषत अरुरोचिषतां नैव अरुरोचिषेताम् अरुरोचिषन्त अरुरोचिषथाः अरुरोचिषेथाम् अरुरोचिषध्वम् अरुरोचिषे अरुरोचिषावहि अरुरोचिषामहि इति इमानि अत्र लङि रूपाणि भवन्ति तत्र विधिलिङ्ग आरभ्यरूपाणि वयम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंहृतिं प्रति अस्माभिः नीयते इतोपि अन्ये विचाराः अत्र पाठे वर्तन्ते दलप्रयोजनानि सन्ति सैद्धान्तिकाः च केचन विचाराः सन्ति अतः
तान् वयम् अग्रिमे पाठे पठिष्यामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैरुण्णैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे तिङन्ते सन् प्रकरणस्यास्य षष्ठः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।